कालिका अष्टकम् विरञ्चादिदेवाश्रयस्ते गुणास्त्रीं समाराध्यकालिं प्रधाना बभू अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवा जगत्मोहिनीयं तु वाग्वातिनीयम् सुरत्पोषिणी शत्रुसंहारणीयम् वचस्तम्बनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विन्दन्ति देवा यं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान्यथा तथा ते कृतार्था भवन्तीति नित्यम् स्वरूपं त्वदीयं न विन्दन्ति देव सुभक्तानुरक्ता लसत्पूतचित्ते सदा विभवस्ते सुधाधौ तपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवा चिदानन्दकन्द हसन्मन् शरच्चन्द्रकोटी प्रभा मुनिन्नाम् मुनीन्नां कवीनां हृदि ज्योतयन्तम् स्वरूपं त्वदीयम् न विन्दन्ति देवा महामेघकाली सुरक्तापि शुभ्रा कदाचित् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवा क्षमा स्वापराधं महागुप्तभावम् मयक्लोकमध्ये लोकमध्ये प्रकाशीकृतञ तव ध्यानपूतेन चापल्यभावा स्वरूपं त्वदीयं न विन्दन्ति देवा यदि ध्यानयुक्तं पठेद्यो मनुष्य सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मुते चापि मुक्ति स्वरूपं त्वदीयं न विन्दन्ति देवा इति कालिका अष्टकं सम्पूर्णम् श्रीस्वामी समर्थ नमस्कार हे स्तोत्र तुम्हाला आवडले असल्यास तसाच हा व्हिडिओ तुम्हाला जर आवडला असेल तर कृपया या, या व्हिडिओला लाईक करा शेअर करा सबस्क्राईब करा आणि कमेंट पण करा कसं वाटला व्हिडिओ ते थे। थँक्यू धन्यवाद